लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। लघुसिद्धान्तकौमुद्याः अच्सन्धिप्रकरणम् अस्माभिः प्रविष्टमस्ति। तत्र अस्मिन् अध्याये यण् सन्धिः तथा च अयादिसन्धिः अध्येतव्यः। आदौ तस्य पीठिकारूपेण सन्धिषु यानि पारिभाषिकपदानि संहिता सन्धिः सन्धिकार्यम् एवञ्च आदेशः आगमः लोपः तेषाम् अर्थः अस्माभिः ज्ञातः। ततश्च सूत्रेषु विभक्तीनाम् अर्थः कथं भवति इत्यपि ज्ञातवन्तः। अग्रे अद्य यण् सन्धिः आरम्भणीयः। ततः पूर्वं सूत्राणि पठित्वा पाठस्य आरम्भं कुर्मः। इको यणचि एचोयवा यावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृतिधातौ वासुप्यापिशलेः औतोंशसोः एङ्पररूपम् ओमाङोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडिते डाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वा छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसिङसोश्च ऋत उत ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हषि च। सन्धिः इत्युक्ते वर्णव्यत्ययः। स च व्यत्ययः त्रिप्रकारकः भवति। आदेशः यत्र स्थितस्य वर्णस्य स्थाने नूतनः वर्णः भवति। आगमः स्थितानां वर्णानां मध्ये पूर्वतनवर्णाः तथैव तिष्ठन्ति तेषां मध्ये नूतनवर्णस्य योजनं भवति। लोपः पूर्वं दृष्टस्य वर्णस्य अदर्शनम् इत्युच्यते। एतेषां त्रयाणामपि सूत्रे वचनं तु कार्यं प्रथमा विभक्त्या क्रियते। आदेशः आगमः अथवा लोपः अन्यानि अपि यानि कार्याणि भवन्ति प्रत्ययः इत्यादि तेषां बोधनं सूत्रे प्रथमा विभक्त्या क्रियते। अतः आदौ यत्किमपि सूत्रं पश्यामः तत्र प्रथमा विभक्तौ किमुच्यते इति ज्ञातव्यं। तदा सूत्रेण किं विधीयते इति ज्ञायते। ततश्च कुत्र भवति तत् कार्यं, कस्य स्थाने आदेशः, कस्य लोपः, कस्य आगमः इति चेत् तत्र षष्ठी विभक्तौ यद् भवति तत् स्थानी इत्युच्यते। तस्य स्थाने कार्यं भवति। कदा भवति इति निमित्तं यदा वयं ज्ञातुमिच्छामः तदा सामान्यतः विभक्तिद्वयेन तत्र निर्देशः क्रियते। सप्तमी विभक्तिः पञ्चमी विभक्तिः। सप्तमी विभक्तौ किमपि निमित्तम् उच्यते चेत् स्थानिनः अव्यवहितपरं भवति तत् निमित्तम्। अत एव परनिमित्तम् इत्युच्यते। Anything which is indicated by Saptami will be placed immediately after the sthani. एवमेव पञ्चमी विभक्तौ यन्निमित्तम् उच्यते तत्तु स्थानिनः अव्यवहितपूर्वं भवति। अत एव पूर्वनिमित्तम्. So these relations can be reversed. Saying the Saptami is immediately after the Sthani means the Sthani is immediately before the Paranimitta. Similarly,
The Purva Nimitta is immediately before the Sthani means the Sthani is immediately after the Purva Nimitta. Atayeva Tasmat Parasya. Tasmad ityatra Purvanimittam uchyate. Purvanimittat parasya sthaninaha sthane. So that which is the sthani. Paranimitte pare. So pare parataha ubhayam upayoktum shakyate. It means when immediately followed by karyam bhavati iti vakyam samanyataha vidhisutreshu bhavati. So if we are able to derive this sentence, we should be able to understand what exactly is happening. Tadeva lakshyam asit. तत्र अभ्यासस्य चर्चा अग्रिमसप्ताहे भविष्यति. गतवर्गे यदा प्रश्नाः दृष्टाः मया, केचन प्रश्नाः पुनः पुनः तत्र पृष्टाः, केषाञ्चित् प्रश्नानाम् उत्तरं ददामि, किन्तु गतवर्गे पृष्टानां सर्वेषामपि प्रश्नानाम् उत्तराणि एक्सेल् शीट् मध्ये योजितानि सन्ति. अतः पश्यन्तु. तत्र प्रश्नत्रयं पुनः पुनः पृष्टम्, अतः उत्तरं दातुम् इच्छामि. आदेशः आगमः एतयोः भेदः सूत्रात् कथं ज्ञायते इति प्रश्नः. सूत्रे उभयमपि प्रथमा विभक्त्या एव निर्दिश्यते, अतः साक्षात् भेदः ज्ञातुं न शक्यते. तथापि आगमानां स्वरूपं किञ्चित् विशिष्टं भवति. तत्र नुम् नुट् नुक् इति वदामः. तत्र सामान्यतः आगमेषु टकारः मकारः अथवा ककारः इत्संज्ञकवर्णरूपेण योज्यते. अडागमः इत्युक्ते अट् इत्यत्र टकारः अस्ति. कुक् आगमः तत्र क अन्ते हलन्त्यम् इत्यनेन इत्संज्ञा भवति. तत्र वर्णत्रयं भवति सामान्यतः. इट् इस् जस्ट् अ क्लू. सर्वेषामपि आगमानां भवति इति नास्ति. यदि साक्षात् दृष्ट्वा न ज्ञायते तदा व्याख्यानं दृष्ट्वा अस्माभिः ज्ञातव्यं भवति. केवलं शब्दं दृष्ट्वा तत्र भेदः साक्षात् न ज्ञायेत. प्रकरणात् ज्ञायते, व्याख्यानात् ज्ञायते. एवमेव पंचमी षष्ठी विभक्त्योः भेदः कथं ज्ञायते इति पुनः प्रश्नः. तत्रापि समानम् उत्तरं व्याख्यानतः ज्ञायते. इकः इत्युक्ते इकः इति षष्ठी वा पंचमी वा साक्षात् प्रसंगं विना वक्तुं न शक्यते. प्रसंगं दृष्ट्वा कदाचित् ज्ञायते, किन्तु ततोपि उत्तमः मार्गः व्याख्यानं दृष्ट्वा. सामान्यतः व्याख्यानेषु तत्र दीयते स्पष्टं का विभक्तिः इति, अथवा तद्वाक्यं दृष्ट्वा अपि ज्ञातुं शक्यते का विभक्तिः इति. सो विथौट् अ रेफरेन्स्, एतत्तु कृपया सर्वदा स्मरन्तु. तद्दिने कार्डोना महोदयेन अपि उक्तं. सो अष्टाध्यायी सूत्राणि केवलं स्वातन्त्र्येण अध्येतुं न शक्यानि. You cannot independently study the Ashtadhyayi without help from any person or a book. अस्माकं या परम्परा अस्ति व्याख्यान परम्परा, तस्याः आधारेण एव अस्माभिः अध्ययनं क्रियते. अग्रे यदा प्रौढस्तरं प्राप्नुमः तदा तत्र किञ्चित् चर्चां कर्तुं शक्नुमः, इदं युक्तं वा इदम् अयुक्तं वा इति. किन्तु प्राथमिकस्तरे शास्त्रस्य मर्यादायाः अवगमनार्थं व्याख्यानस्य आधारेण एव अस्माभिः अध्ययनं कर्तव्यं. गुरुमुखेन कर्तव्यं, व्याख्यानादीनाम् आधारेण कर्तव्यं. नो चेत् तत्र यः अर्थः विवक्षितः तस्य अर्थस्य अवगमनं न भवति. अपरः प्रश्नः आसीत्, तत्र शब्दरूपाणि कथं भवन्ति, विशिष्य प्रत्याहाराः यदा उच्यन्ते तत्र चर् इत्युक्ते किं शब्दवद् भवति, सामान्य रेफान्त शब्दवद् भवति वा इत्यादि. मया पूर्वमपि उक्तं, तत्र सामान्यः मरुत् शब्दः स्वीकर्तुं शक्यते. यथा मरुत् मरुतौ मरुतः, एवमेव चर् चरौ चरः, अच् अचौ अचः, हल् हलौ हलः इत्यादि
तथा एव रूपाणि भवन्ति। यद्यपि रेफान्तशब्दानां केचन विशिष्टनियमाः भवेयुः, तादृशनियमाः तत्र प्रत्याहारेषु न प्रयुज्यन्ते असन्देहार्थम्. So don't get distracted by any rare shabda forms. They are like a normal halanta shabda. You can take marut as the template. So maruta marudbhyam marudbhihi. So chara charbhyam charbhihi. Acha ajbhyam ajbhihi. Ityevam eva rupani bhavanti. विशिष्ट शब्द रूपाणि यत्र भवन्ति तत्र वक्ष्यामि, नास्ति चेत् सामान्यतः एवमेव स्वीकर्तुं शक्यते। इदानीं वस्तुतः सन्धिप्रकरणं प्रविशामः। एतावत् पर्यन्तं वस्तुतः अध्यायद्वये यदधीतम्, अस्मिन् अध्याये आदौ खण्डद्वये यदधीतं तत्सर्वमपि पीठिकारूपेण एव। वस्तुतः व्याकरणस्य विधिः कथं भवति इति ज्ञातुम् अस्माभिः सन्धिनियमाः ज्ञातव्याः। अद्य कश्चित् बहु जनप्रियः सन्धिः यण् सन्धिः। प्रायः यण् सन्धिः कथं भवति इति ज्ञायते एव, किन्तु व्याकरणदृष्ट्या कथं भवति, तत्र नियमस्य स्वरूपं कथं भवति, तत्र अन्ये विशिष्टाः अंशाः के सन्ति इति ज्ञातुं वयं प्रयत्नं कुर्मः। तत्र यदा सन्धिः इत्युच्यते, सामान्यतः व्याकरणे प्रायः श्रुतं स्यात् पञ्चसन्धिप्रकरणम् इति बहु प्रसिद्धम् अस्ति। पञ्चसन्ध्यन्तम् इति वदन्ति, पञ्चसन्धिप्रकरणम् इति वदन्ति। सो तत्र पञ्चप्रकरणानि सन्ति. देर् आर् 5 प्रकरणास् विच् टुगेदर् फार्म् द पञ्चसन्धिप्रकरणम्। कानि तानि पञ्चप्रकरणानि इति चेत् अच् सन्धिः अथवा स्वरसन्धिः, प्रकृतिभावः, हल् सन्धिः अथवा व्यञ्जनसन्धिः, विसर्गसन्धिः, स्वादिसन्धिः। एतानि पञ्चप्रकरणानि भवन्ति। आहत्य पञ्चसन्धिप्रकरणम् इति व्यवहारः अस्ति। सिद्धान्तकौमुद्यामपि एवं पञ्चप्रकरणानि सन्ति। तत्र स्वरसन्धिः, व्यञ्जनसन्धिः, विसर्गसन्धिः इति प्रायः सर्वैः ज्ञायते। यत्र स्वराणाम् आदेशः भवति सः स्वरसन्धिः, व्यञ्जनानाम् आदेशः आगमः इत्यादि भवति सः व्यञ्जनसन्धिः, विसर्गस्य परिवर्तनं यत्र भवति सः विसर्गसन्धिः इति सामान्यज्ञानं। तत्र विसर्गसन्धौ विशिष्टाः अंशाः बहवः सन्ति पाणिनीयव्याकरणदृष्ट्या, तदनन्तरं जानीमः। प्रकृतिभावः इत्युक्ते वस्तुतः प्रकृतिभावः सन्धिः न, अपि तु सन्धिनिषेधः। प्रकृति इत्युक्ते मूलरूपं, यत्र सन्धिनियमः अस्ति वस्तुतः सन्धिः भवेत्, किन्तु सन्धिः न भवति इति विशिष्य केनचित् नियमेन उच्यते, सः प्रकृतिभावः इत्युच्यते। प्रकृतिभावः सन्धेः अभावः, विशिष्य अच् सन्धेः अभावः। अच् सन्धि नियमः अस्ति. So the conditions for a particular ach sandhi are present, but the sandhi is prevented. Saha prakriti bhavaha ityuchyate. Tani sutrani prakriti bhavam bodhayitum sutrani yani santi tani prathak prakarane santi. Evameva swadi sandhihi ityukte tatra su iti pratyayah. अस्माभिः सुप्तिङन्तं पदम् इत्यत्र पदसंज्ञा अधीता, सुबन्तं तिङन्तं पदसंज्ञं भवति। सुप् इत्युक्ते किम् इति चेत्, सुप् इति कश्चित् प्रत्याहारः भवति। सु औजस् अम् औक्षस् इत्यादि 21 प्रत्ययाः सन्ति, तेषां सुप् इति प्रत्याहारः। तत्र प्रथमः प्रत्ययः अस्ति सु इति प्रत्ययः। सु आदि स्वादि इति भवति। अर्थात् यदा वयं राम इति प्रातिपदिकम् अस्ति, तस्मात् प्रातिपदिकात् यदा सु प्रत्ययस्य योजनं कुर्मः अथवा अन्येषां केषाञ्चित् प्रत्ययानां योजनं कुर्मः,
तत्र कानिचन विशिष्टकार्याणि भवन्ति। तानि कार्याणि तत्र स्वादिसन्धिः इति उदाह्रियन्ते। सु आदि सु इत्यादि प्रत्यये कृते प्रत्ययस्य योजने कृते यः सन्धिः भवति सः स्वादिसन्धिः इति उच्यते। एवं च सिद्धान्तकौमुद्याम् अन्येषु व्याकरणग्रन्थेषु पञ्चसन्धिप्रकरणम् इति भवति। किन्तु लघुसिद्धान्तकौमुद्यां तु वस्तुतः प्रकरणत्रयमेव अस्ति। तत्र आदौ अच् सन्धिप्रकरणे स्वरसन्धिविधायकानि सूत्राणि सन्ति, प्रकृतिभावसूत्राणि अपि तत्रैव योजितानि सन्ति। यतोहि प्रकृतिभावः इति अच् सन्धेः एव निषेधः, उभयमपि अच् सन्धिप्रकरणे योजितमस्ति। हल् सन्धि अथवा व्यञ्जनसन्धिप्रकरणं पृथगस्ति। विसर्गसन्धिप्रकरणम् इति एकस्मिन्नेव प्रकरणे विसर्गसन्धिः स्वादिसन्धिः इति उभयं योजितमस्ति। वस्तुतः वयं यदा सामान्यतः अध्ययनं कुर्मः विसर्गसन्धिः इत्येव अध्ययनं कुर्मः, ते सर्वे सन्धयः अत्र भवन्ति। एवं च लघुसिद्धान्तकौमुद्यां यद्यपि त्रीण्येव प्रकरणानि सन्ति, अच्सन्धिप्रकरणं, हल्सन्धिप्रकरणं, विसर्गसन्धिप्रकरणम् इति, तथापि पञ्चसन्धिप्रकरणे यद्यद् ये सन्धयः सन्ति तेषां सर्वेषां प्रमुखानि सूत्राणि अत्र सन्ति। वयं जानीमः एव लघुसिद्धान्तकौमुद्यां सर्वं नास्ति, सिद्धान्तकौमुद्याः संक्षेपः। अतः संक्षेपरूपेण मुख्यतः ये नियमाः ज्ञातव्याः ते सर्वे त्रिषु प्रकरणेषु निबद्धाः सन्ति लघुसिद्धान्तकौमुद्याम्। एतान्येव त्रीणि प्रकरणानि अस्माभिः अधीयन्ते। तर्हि तत्र प्रथमं प्रकरणमपि अस्ति अच् सन्धिप्रकरणम् इति। अच् सन्धिः इत्युक्ते किम्? अचां स्थाने आदेशः। अच् अ इ उण् ऋलक् ए ओङ् ऐ औच् अकारादारभ्य औकारपर्यन्तम् अच् वर्णाः, तेषां स्थाने आदेशः एव अच् सन्धिः इत्युच्यते। तत्र लोपः नास्ति अच् सन्धिषु, आगमः नास्ति, आदेशः एव अस्ति। अच् सन्धि is purely made up of adeshas. The adesha is in place of an ach. आदेशे अज्वर्णः अपि भवितुमर्हति, हल् वर्णः अपि भवितुमर्हति। यथा यण् सन्धिः चेत् तत्र आदेशः यकारः, सः अच् न, किन्तु कस्य स्थाने भवति? ईकारस्य स्थाने, इकारस्य स्थाने यकारः भवति। अतः अच् सन्धिः इत्यत्र स्थानी अच् भवति इत्यर्थः। तस्य अचः स्थाने आदेशः अच् सन्धिः इत्युच्यते। तत्र आदेशः एव अस्ति, लोपः नास्ति, आगमः अपि नास्ति अच् सन्धिषु इति प्रथमः अंशः। द्वितीयः बहुमुख्यः अंशः, अच् सन्धिप्रकरणे सर्वाणि सूत्राणि अच् सन्धिविधायकानि न भवन्ति लघुसिद्धान्तकौमुद्याम्। Please remember, it's a very important point because people keep asking. It is not that all sutras in the Ac Sandhi Prakaranam of the Laghu Kaumudi or the Siddhanta Kaumudi, they are not Ac Sandhi sutras. Ashtadhyayam Niveshaha Bhinnaha, Laghu Siddhanta Kaumudyam, Siddhanta Kaumudyam, Sutrakramaha Bhinnaha. तत्र लघुसिद्धान्तकौमुद्याम् अच्सन्धिप्रकरणे बहुविधानि सूत्राणि सन्ति। संज्ञासूत्राणि भवन्ति, परिभाषासूत्राणि भवन्ति, हल् सन्धिसूत्राणि कानिचन भवन्ति, सन्धिनिषेधसूत्राणि अपि भवन्ति। So please keep aside that you are studying only अच्सन्धि सूत्रास्. प्राधान्येन अच्सन्धिः स्वीक्रियते, किन्तु तत्र मध्ये सन्धिः इति एकं कार्यं न। कदाचित् किं भवति, तत्र एकं सन्धिं कुर्मः,
ततः द्वितीयं सन्धिं कुर्मः, ततः तृतीयं सन्धिं कुर्मः इत्येवं भवति। तत्र एवं क्रमेण यद्यदागच्छति तत् सर्वमपि अत्र बोधयति भट्टोजिदीक्षितः, वरदराजः अपि तथैव। अतः अच्सन्धिप्रकरणे प्राधान्येन अच्सन्धिविधायकानि सूत्राणि भवन्ति, अन्यान्यपि बहूनि सूत्राणि अत्र सन्ति, तेषाम् अवगमनमपि अस्माभिः प्राप्यते एव। कानि कानि सूत्राणि इति एकैकं सूत्रं यदा पश्यामः तदा ज्ञायते। अच्सन्धिः इत्यत्र कति सन्धयः सन्ति इति चेत् 7 प्रभेदाः सन्ति अच्सन्धीनां। यण्, अयादिसन्धिः अथवा यान्तवान्तादेशसन्धिः इत्यपि उच्यते, गुणसन्धिः, वृद्धिसन्धिः, सवर्णदीर्घसन्धिः, पररूपसन्धिः, पूर्वरूपसन्धिः इत्येवं 7 सन्धयः सन्ति अच्सन्धिषु। सन्धीनां नामानि सर्वत्र आदेशम् आश्रित्य एव सन्ति। यण् सन्धिः इत्युक्ते तत्र यण् आदेशः भवति। अयादिसन्धिः इत्युक्ते तत्र अयादयः, अय् अव् आय् आव् इति अयादयः आदेशाः भवन्ति। गुणसन्धौ गुणः, गुणः इति व्याकरणस्य संज्ञा अग्रे पठिष्यामः। अकारः, एकारः, ओकारः गुणः इत्युच्यते। गुणः आदेशः भवति। वृद्धिसन्धौ वृद्धिः, वृद्धिः इत्यपि आ ऐ औ एतेषां संज्ञा, वृद्धिः आदेशः भवति। सवर्णदीर्घः आदेशः भवति। पररूपम् आदेशः भवति, पूर्वरूपम् आदेशः भवति। इत्येवम् आदेशम् आश्रित्य सन्धीनां नामानि दत्तानि सन्ति। 7 सन्धयः सन्ति। तत्रापि यथा चित्रे दृश्यते यण् अयादिः इत्येतौ सन्धि भिन्नौ, दे हैव समथिंग डिफरेंट। गुण, वृद्धि, सवर्ण, दीर्घ, पूर्वरूप, पररूपयोः कश्चित् अंशः भिन्नः अस्ति। सः कः अंशः इति जानीमः अग्रे, but just note that the colors are not random. So yण् and ayadi are of one type, whereas the rest 5 are of another type. So tatra prathamaha यण् सन्धिः अधुना अस्माभिः आरभ्यते। इदं सूत्रं तु बहुवारं श्रुतं। तत्र वैयाकरणानां प्रियं सूत्रम् इत्यपि वदन्ति, यतोहि बहुवारं बहुषु प्रसङ्गेषु उदाहरणत्वेन इदं सूत्रम् अस्माभिः उपयुज्यते। सूत्रस्य वस्तुतः अध्ययनम् अधुना क्रियते। इको यणचि इति सूत्रम्। इतः एव अस्माभिः अष्टाध्यायी पारायणमपि आरब्धमस्ति। षष्ठाध्याये प्रथमपादे 77तमम् इदं सूत्रं भवति। इकः स्थाने यण् स्यात् अचि संहितायां विषये इति सूत्रार्थः लघुसिद्धान्तकौमुद्यां दीयते। क्रमशः कथम् अयम् अर्थः भवति इति जानीमः। तत्र अनुवृत्तिं पश्यामः चेत् अधिकारः अस्ति। अत्र यद्यपि अनुवृत्तिः इति शीर्षकं दीयते, अधिकारः अनुवृत्तिः उभयम् अस्माभिः स्वीक्रियते। The difference between adhikara and anuvritti is adhikara is just a heading which is carried over many sutras. Swayam tatra kimapi karyam na bhavati. Kevalam शीर्षकरूपेण तिष्ठति अधिकारः। अनुवृत्तिः इति तु यत्र अस्ति अस्मिन् सूत्रे अपि किञ्चित् कार्यं भवति, अग्रिमसूत्रेषु अपि स्वीक्रियते इति सूक्ष्मः भेदः अस्ति। अस्माभिः अत्र उभयं प्रदर्श्यते। अत्र संहितायाम् इति अधिकारः इको यणचि इति सूत्रं भवति। इदं विधिसूत्रम् अस्ति। यण् इकः यण् अचि यणादेशः अनेन सूत्रेण विधीयते। तत्र विधिसूत्रस्य अवगमनं प्राप्तुम् एकं क्रमम् अनुसरामः। So it is
Very easy if we follow the steps to understand a sutra. कः क्रमः इति चेत् आदौ पदविभागः कानि कानि पदानि सन्ति सूत्रे इकः यण् अचि इति पदत्रयम् अस्मिन् सूत्रे अस्ति अधिकारः संहितायाम् सूत्रे विद्यमानानि पदानि ततः अधिकारः अनुवृत्तिः इदम् उभयं योजयामः चेत् सम्पूर्णसूत्रं लभ्यते सम्पूर्णसूत्रम् इत्युक्ते किम् we put together all related words whether they are in the sutra itself or coming from the earlier sutras tarhi samhitayam ikah yan achi iti सूत्रं भवति इति अध्याहारः सामान्यतः सूत्रेषु क्रियापदं न उच्यते तत्र सर्वत्र अस्ति भवति स्यात् इत्येवं क्रियापदस्य अध्याहारः क्रियते प्रथमा विभक्तौ यदस्ति तद् भवति यण् भवति यण् स्यात् उभयोः अर्थः समानः so that is just we take it, it is implied to complete the meaning of the sutra. Tatah किं करणीयं विभक्तिः इदानीं तु ज्ञायते विभक्तिं जानीमः चेदेव सूत्रस्य अर्थं ज्ञातुं शक्नुमः संहितायाम् इति संहिता शब्दस्य सप्तमी विभक्तिः एकवचनम् इकः इति इक् शब्दस्य षष्ठी विभक्तौ एकवचनम् यण् यण् शब्दस्य प्रथमा विभक्तौ एकवचनम् अचि इति अच् शब्दस्य सप्तमी विभक्तौ एकवचनम् पूर्वमेव दृष्टं संहितायाम् इति अधिकारः अस्ति सो यदा संहिता अस्ति अथवा यत्र संहिता अस्ति इत्यर्थः संहितायां सत्यां सो इट इज अ प्रीकंडीशन फॉर द संधि सो संधिः कः इकः यण् अचि कः अर्थः इकः स्थाने षष्ठी विभक्तिः अस्ति षष्ठी स्थाने योगा इकः स्थाने यण् आदेशः भवति यण् भवति स च यण् आदेशरूपः अस्ति प्रथमा विभक्तौ अस्ति इत्यतः इकः स्थाने यण् भवति कदा भवति अचि इत्यस्ति अचि परे तस्मिन् इति निर्दिष्टे पूर्वस्य so whenever I say achi pare the ik which immediately precedes an ach is replaced by yan so ikah sthane yan adeshah bhavati achi pare iti sutrarthah tarhi tat योजयित्वा वयं प्रतिपदार्थं ज्ञातुं शक्नुमः संहितायां सत्यां संहिता इत्युक्ते किं परसन्निकर्ष संहिता यदा वर्णानां सामीप्येन उच्चारणं क्रियते तदा इकः स्थाने इक् इति प्रत्याहारः अ इ उण् ऋलक् अतः इक् इत्युक्ते इ उ ऋ ल तत्र एकं चिह्नमस्ति सर्वे सवर्णाः पूर्वम् अधीतं न विस्मरामः अण् उदित् सवर्णस्य चाप्रत्ययः अविधीयमानः अण् अत्र कः विधीयमानः यदि सः अंशः एतावता न ज्ञातः विधीयमानः प्रथमा विभक्तिः इति मया उक्तम् अतएव अत्र सवर्णग्रहणं नास्ति सो विधीयमानः प्रथमा विभक्त्या निर्दिश्यते यण् सः तत्र सवर्णग्रहणं नास्ति अविधीयमानः अण् इक् इति अविधीयमानः अच् इत्यपि अविधीयमानः अतः उभयत्र सवर्णग्रहणम् अस्ति इकारस्य ये सवर्णाः सर्वे एवं उकारस्य एवं अचि अचि परे इत्युक्ते अकारस्य सर्वे सवर्णाः गृह्यन्ते सो वेदर दिस इक् can be hrasva dirgha the following ach can also be hrasva dirgha now that we have understood savarna grahana
पाणिनीयव्याकरणे सर्वत्र इकारस्य ईकारस्य वा उकारस्य ऊकारस्य वा इति पृथक् निर्देशः अस्माभिः करणीयः नास्ति। केवलम् इक् इति वदामः चेत् it is implied that you are taking everything unless there is some other contradictory statement. इकः स्थाने इक् इति प्रत्याहारः यण् आदेशः भवति। यण् इति प्रथमा अतः आदेशः भवति इत्यर्थः। तत्र यण् इत्यपि प्रत्याहारः। हयवरट् लण् हयवरल इति चत्वारः वर्णाः। अचि परे अच् इत्यपि प्रत्याहारः अकारादारभ्य औकारपर्यन्तम्। इत्येवं सूत्रे सर्वेषां पदानाम् अर्थः ज्ञातः। ततः सूत्रस्य सम्पूर्णः अर्थः। इकः स्थाने यण् स्यात् अचि परे संहितायां विषये। संहितायां सत्यां and संहितायां विषये are both synonymous. It means that samhita is not a material entity which is present, it is abstract. So when there is closeness among letters ityarthah. Samhitayam iti sandhishu sarvatra bhavati. तत्तु विस्तरेण पठितवन्तः। कुत्र नित्या भवति कुत्र विकल्पेन भवति। यदा संहिता अस्ति तदा इदं कार्यं भवति इति निर्णयः। तर्हि किं ज्ञातमिदानीम्? इकः स्थाने इक् इत्युक्ते किम्? इ उ ऋ ल। अचि परे अच् इत्युक्ते अकारादारभ्य चकारपर्यन्तम् ऐ औच् पर्यन्तम्। किं भवति? यण् भवति। यवरल इत्येते वर्णाः भवन्ति। आदेशः इत्युक्तत्वात् इ उ ऋ ल are replaced or substituted by यवरल इत्यर्थः। अत्र कश्चित् प्रश्नः भवति अथवा प्रश्नम् उत्पादयामि, यतोहि वयं सन्धिं जानीमः। So we automatically do the correct substitution. तथापि अत्र इकः स्थाने यण् स्यात् इत्येव सूत्रेण उक्तं। तर्हि इकारस्य स्थाने वकारः भवति वा? ऋकारस्य स्थाने यकारः भवति वा? So can I replace any ik with any यण्? तत्र कोऽपि नियमः अस्ति वा इति प्रश्नः भवत्येव। यत्र स्थानी इत्यत्र बहवः वर्णाः सन्ति, आदेशः इत्यत्रापि बहवः वर्णाः सन्ति, तत्र कथं निर्णयः? इस् देर् सम् नियमः अस्ति वा इति प्रश्नः। अस्त्येव नियमः। तत्र द्विविधः नियमः। अस्मिन् सन्धौ वस्तुतः द्वेधा निर्णयः कर्तुं शक्यते। तत्र एकं नियमं सः अत्र बोधयति, अपरं नियमम् अग्रिमसन्धौ अयादिसन्धौ अपरं नियमं बोधयति वरदराजः। तत्र व्याकरणशास्त्रे बहु मुख्यः अयं नियमः अस्ति। कथं निर्णयः क्रियते इति चेत् तत्र परिभाषा अस्ति। यत्र अस्माकं सन्देहः एवं वा किं करणीयं पूर्वमपि उक्तं, सूत्रस्य अर्थं ज्ञातुम् अथवा सूत्रेण विहितं कार्यं कर्तुं यानि सूत्राणि साहाय्यं कुर्वन्ति तानि परिभाषासूत्राणि भवन्ति। अनियमे नियमकारिणी परिभाषा। अत्र अनियमः अस्ति, अर्थात् इकारस्य स्थाने वकारं करोमि वा, लकारस्य स्थाने यकारं करोमि वा इति अनियमः यत्र भवति तत्र कश्चित् नियमः उच्यते परिभाषासूत्रेण। स्थानेन्तरतमः इति परिभाषासूत्रं प्रथमाध्याये प्रथमपादे एव अस्ति। प्रसंगे सति सदृशतमः आदेशः स्यात् इति सूत्रार्थः। अनुवृत्तिः नास्ति अत्र। स्थाने अन्तरतमः। स्थाने इति सप्तमी विभक्तिः, अन्तरतमः इति प्रथमा। परिभाषासूत्रम् इदं किमुच्यते? स्थाने
नाम प्रसंगे सति। कः प्रसंगः? एकस्य स्थानिनः अनेक आदेश प्रसक्तौ. When there is a context where you have one sthani and a choice of multiple adeshas. इदानीं साक्षात् इकारस्य यकारः भवति इति यदि कदाचित् पाणिनिना उच्यते, एकः एव आदेशः दीयते चेत् तत्र अस्य अपेक्षा नास्ति. यत्र अनेक आदेश प्रसक्तिः, इदानीं यण् इत्यनेन बहवः वर्णाः आदेशत्वेन दत्ताः, एवं यत्र अनेक आदेशस्य प्रसक्तिः अस्ति तत्र किं भवति इति चेत् अन्तरतमः. अत्र अन्तर शब्दस्य सदृशः इत्यर्थः. सदृशतमः, अतिशयेन सदृशः. विद्यमानेषु आदेशेषु यः स्थानिनः अत्यन्तं सदृशः अस्ति सः आदेशः भवति इति सूत्रस्य अर्थः. So if there is a context where for a particular sthani you have a choice of multiple adeshas, you can use this only when you have a choice. यदि तत्र एकः एव आदेशः दीयते, सः सदृशः वा असदृशः वा सः क्रियते एव. यत्र एकस्य स्थानिनः अनेक आदेश प्रसक्तिः अस्ति तत्र सदृशतमः, यः स्थानिना अत्यन्तं सदृशः सः आदेशः भवति इति परिभाषया उच्यते. सादृश्यं नाम किम् इति प्रश्नः. दर्शने सादृश्यं वा? यथा इदानीम् इकारः अस्ति, अहं हकारं लिखामि, हकारः अपि किञ्चित् सदृशः अस्ति. अथवा डकारः अस्ति, सः द्रष्टुं देवनागरी लिप्यां द्रष्टुं किञ्चित् सदृशः अस्ति. तर्हि तत् सादृश्यं वा इति चेत् तत् सादृश्यं न. अत एव वयं संज्ञाप्रकरणे महान्तं कालं व्ययीकृत्य वर्णानां धर्माणां विषये ज्ञातवन्तः. सादृश्यं वर्णानाम् इति चेत् स्थानप्रयत्नादिभिः, उच्चारणस्थानम्, आभ्यन्तरप्रयत्नः, बाह्यप्रयत्नः इति ये वर्णधर्माः तेषां सादृश्यम् एव अस्माभिः स्वीक्रियते. It is not a visual resemblance. We are not talking about writing. वर्णानां परस्परं सादृश्यं तु उच्चारणस्थानेन अथवा बाह्यप्रयत्नादिभिः धर्मैः. तत्रापि बहु मुख्यं भवति उच्चारणस्थानम्. अत्र पश्यामः चेत् अस्माकं किमस्ति? इ, उ, ऋ, ल इति चत्वारः स्थानिनः सन्ति. इकारस्य स्थानं तालु, उकारस्य स्थानम् ओष्ठौ. एतत् सर्वं स्मर्तव्यमेव. इचुयशानां तालु, उपूपध्मानीयानाम् ओष्ठौ. ऋकारस्य मूर्धा, ऋटुरषाणां मूर्धा, लृतुलसानां दन्ताः इत्येवं वर्णोत्पत्तिस्थानानि सन्ति. आदेशे पश्यामः चेत् यकारस्य स्थानं तालु, ईचूय. वकारस्य दन्तोष्ठं, रेफस्य मूर्धा, ऋटुरषाणां मूर्धा, लृतुलसानां दन्ताः. इदानीं स्थानसादृश्यम् अत्र विद्यते, न तु लेखनसादृश्यम्. स्थानम् इत्यत्र तालु तालु, ओष्ठौ दन्तोष्ठं, मूर्धा मूर्धा, दन्ताः दन्ताः. कृपया पश्यन्तु, अत्र समानं भवेदिति नास्ति. सवर्णसंज्ञायाम् अस्माभिः किमुक्तं? तुल्यम् आस्यं प्रयत्नः, समानस्थानं समानधर्मः इति. अत्र तथा नास्ति. आदेशस्य स्थानं समानं भवेदिति न. यद्विद्यते तेषु अत्यन्तं निकटं यदस्ति. अन्तरतमः, सदृशतमः इत्युक्ते
विद्यमानेषु आदेशेषु यः सन्निहितः सः उकारस्य ओष्ठौ इत्यस्ति आदेशेषु कस्यापि ओष्ठौ एव स्थानं नास्ति you don't have a perfect match for ukara but वकारस्य ओष्ठांशः वा अस्ति किञ्चित् साम्यम् अस्ति चेदपि भवति so it says closest it does not say the same sthana तत्तु बहु मुख्यं भवति यत् अस्ति ये वर्णाः अत्र आदेशरूपेण दीयन्ते तेषु यः अत्यन्तं सन्निहितः सः चेतव्यः समानः भवेदिति न सो उकारस्य ओष्ठौ अन्यस्य कस्यापि आदेशस्य ओष्ठांशः नास्ति वकारे तु ओष्ठांशः ईषदस्ति अतः वकारः एव सदृशतमः भवति विद्यमानेषु आदेशेषु यः अत्यन्तं सन्निहितः सः आदेशः भवति इति स्थानेन्तरतमः इति परिभाषासूत्रेण उच्यते समानं भवेदिति न सदृशतमं भवेत् among the choices you have to pick whatever is the closest possible एवञ्च इकारस्य यकारादेशः उकारस्य वकारः ऋकारस्य रेफः लकारस्य लकारः इति निर्णयः अस्माभिः क्रियते कथं क्रियते स्थानेन्तरतमः इति परिभाषाम् आश्रित्य क्रियते अत्र वस्तुतः अस्मिन् सूत्रे अन्यः कश्चित् नियमः अस्ति सो दट् नियम इस् द आर्डर् अग्रे यान्तवान्तादेशसन्धौ वयं पश्यामः यथा संख्यं रेस्पेक्टिव्ली सो फर्स्ट सेकेंड थर्ड फोर्थ इत्यपि अत्र कर्तुं शक्यते तथापि देयर आर सन्धिस् वेयर यू कैन नॉट यूज दैट ओके बहवः सन्धयः सन्ति यत्र समानसंख्या न भवति तत्र सर्वत्र स्थानेन्तरतमः इति सूत्रेण एव अस्माभिः निर्वाहः क्रियते एषः नियमः अत्यन्तं मुख्यः अस्ति अपि च अन्ये विशिष्टाः अंशाः सन्ति अतः अत्र स्थानेन्तरतमः इति सूत्रमेव दत्वा निर्णयः कृतः अस्ति सिद्धान्तकौमुद्यां लघुकौमुद्याम् अपि एवञ्च वयं किं ज्ञातवन्तः इदानीम् इको यणचि इकः स्थाने यण् स्यात् इत्युक्ते इकारस्य स्थाने यकारः उकारस्य वकारः ऋकारस्य रेफः लकारस्य लकारः आदेशः भवति कदा भवति अचिपरे किम् उदाहरणं पश्यामः सुधी उपास्यः इति उदाहरणं तत्र सुध ई इत्यत्र ईकारः अस्ति उपास्यः इत्यत्र उकारः ईकारः इक् वर्णेषु अन्तर्भवति उकारः अच् वर्णे अन्तर्भवति इकः अचिपरे यण् आदेशः भवति so the ik is replaced by yan which is yakara because of sthanentaratamah yakaraha eva adeshah bhavati उकारः निमित्तं तथैव तिष्ठति तस्य परिवर्तनं नास्ति ईकारस्य स्थाने यकारादेशः इति यण् सन्धिः भवति सुध्युपास्यः इति रूपं भवति सुधी उपास्यः इको यणचि इत्यनेन ईकारस्य स्थाने यकारादेशे कृते सुध्युपास्यः इति रूपम् कः अर्थः सुधीभिः उपास्यः सुधी इत्यस्य शोभना धीः यस्य बुद्धिमान् पंडितः इत्यर्थः सुधीभिः पंडितैः उपास्यः उपासनं कर्तुं योग्यः आराधनीयः he deserves to be worshipped or he who is worshipped by the wise men
अत्र सुध्युपास्यः भगवान् श्रीहरिः इत्यर्थः सामान्यतः स्वीक्रियते। अन्ये अपि भगवान् इत्यर्थः सामान्यतः यः विद्वद्भिः उपास्यते सः सुध्युपास्यः। अन्यानि उदाहरणानि मधु अरिः। अत्र उकारः अस्ति, इक् अचिपरे वकारादेशः। मध्व अरिः मध्वरिः। मधोः अरिः। अत्र मधु इति कश्चित् दैत्यः, तस्य शत्रुः मध्वरिः। मधुसूदनः भगवान् विष्णुः इत्येव अर्थः। धातृ अंशः। धातृ इत्यत्र ऋकारः, इक् अचिपरे ऋकारस्य स्थाने रेफादेशः धात्रंशः। धातुः अंशः। धाता ब्रह्मा सृष्टिकर्ता इत्यर्थः, तस्य अंशः भागः इति पदस्य अर्थः। ल आकृतिः लाकृतिः। अत्र ल इति एकः एव वर्णः। सो लकारस्य स्थाने लकारः आदेशः भवति। आकृतिः ल प्लस आ इज ला, सो लाकृतिः। अर्थः कः? सो दिस इज लिवर्णस्य आकृतिः इव आकृतिः यस्य सः इति यौगिकः अर्थः। So it is just something which resembles the shape of the likara. यथा कश्चित् लृट् इति लेखनीयम्। लृट् इति लेखनीयं, सः एवं लिखति चेत् अत्र लाकृतिः न भवेत् इति उपयोगः कर्तुं शक्यते। So lakriti literally is the form, the shape of likara. तत्र प्रसंगानुगुणं भिन्नम् अर्थमपि वदन्ति। केचन वदन्ति तत्र यदा श्रीकृष्णः वंशीं वादयन् तिष्ठति, so his foot, that is if you have seen the standard pose of Krishna standing, where he is standing like one foot in front of the other, which is slightly bent, so that bend resembles this. अतः लाकृतिः इत्यनेन श्रीकृष्णः अपि उच्यते इति प्रसंगवशात् व्याख्यानं कर्तुं शक्यं, डिपेंडिंग ऑन वेयर इट इज यूज्ड। पदस्य अर्थः तु लवर्णस्य आकृति सदृशी आकृतिः यस्य इत्यर्थः। एवं च एतानि चत्वारि उदाहरणानि सुध्युपास्यः, मध्वरिः, धात्रंशः, लाकृतिः इति सूत्रे दीयन्ते। So if you look at the Laghu Kaumudi, these are the 4 examples. सामान्यतः किं भवति? प्रसिद्धानि उदाहरणानि भवन्ति सूत्रस्य, यानि ग्रन्थे उक्तानि। इदानीम् इको एणचि इति सूत्रस्य विवरणं दातुं यदि परीक्षायां पृच्छ्यते, तत्र 4 अपि उदाहरणानि लेखनीयानि। सूत्रं, सूत्रस्य पदविभागः, सूत्रार्थः, तत्र उदाहरणं यदा दीयते केवलम् एकम् उदाहरणं दत्वा न समापनीयम्। So what are the different aspects? इक् इत्यत्र 4 वर्णाः सन्ति चेत् चतुर्णामपि उदाहरणं दातव्यं, स एव क्रमः भवति। अतः एतानि प्रसिद्धानि उदाहरणानि इको एणचि इत्यस्य। यण् सन्धिः तु अत्यन्तं प्रसिद्धः, यत्र यत्र पश्यन्ति तत्र सर्वत्रापि लभ्यते। कानिचन उदाहरणानि अत्र संगृहीतानि सन्ति। कुमारसम्भवस्य प्रथमः श्लोकः, अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः इत्यत्र प्रथमपदे एव यण् सन्धिः अस्ति। अस्ति उत्तरस्याम्। अस्ति इत्यत्र इकारः, उ इति अच्, इको एणचि इति उकारे परे इकारस्य यकारादेशः। यण् सन्धिं भवन्तः सर्वे जानन्त्येव, तत्र सन्देहः नास्ति। किन्तु इतः परं यदा
श्लोकः अथवा किमपि वाक्यं पठ्यते तत्र व्याकरणस्य भाषा अभ्यसनीया. So you have to practice putting it in a shastric sentence, shastric structure. किमुच्यते तदेव उच्यते. इको यणचि इति सूत्रं स्मर्तव्यम्. उकारे परे इकारस्य यकारादेशः. अयमेव अभ्यासः अपेक्ष्यते. सूत्रं स्मर्तव्यं. किं निमित्तं, कस्य स्थाने कः आदेशः. इदं ज्ञायते चेत् स्पष्टं ज्ञानं भवति इको यणचि इत्यस्य. एवमेव वाल्मीकिरामायणस्य प्रथमः सर्गः संक्षेपरामायणम् इत्युच्यते. सीताप्यनुगता रामं शशिनं रोहिणी यथा. सीता रामम् अनुगता. कथम् अनुगता? यथा रोहिणी शशिनम् अनुगच्छति. रोहिणी नक्षत्रं चन्द्रमः यत्र यत्र गच्छति तत्र तेन सहैव रोहिणी नक्षत्रमपि गच्छति. एवमेव रामः यदा वनं गतवान् सीता अपि तस्य पृष्ठतः गतवती इत्यर्थः. अपि अनुगता, अप्यनुगता. तत्र किमस्ति? इको यणचि इत्यनेन अकारे परे इकारस्य स्थाने यकारादेशः. भगवद्गीतायाः अत्यन्तं प्रसिद्धः श्लोकः. कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि. कर्मण्येव. अन्ये अपि सन्धयः अत्र सन्ति. मया तु यण्सन्धिः एव प्रदर्श्यते. कर्मणि एव, कर्मण्येव. इको यणचि इति सूत्रेण एकारे परे इकारस्य यकारादेशः. अस्त्वकर्मणि. सङ्गः अस्तु सङ्गोऽस्तु इत्यस्ति. अस्तु अकर्मणि इत्यत्र इको यणचि इत्यनेन अकारे परे उकारस्य वकारादेशः. सो उ इत्यस्य स्थाने वकारः आदेशः अस्ति. अस्तु अकर्मणि, अस्त्वकर्मणि. स्कन्दपुराणस्य अयं कश्चित् श्लोकः. तत्र काचित् नदी, सरस्वती नदी वदति, विष्णुं प्रति वदति. पित्रादेशं विना नाहं पदमेकमपि क्वचित् गच्छामि तस्मात् कोऽप्यन्यः उपायश्चिन्त्यतां हरे. पित्रादेशं, पितृ आदेशं समासः. पितुः आदेशः. तत्र पितृ आदेश इति स्थिते इको यणचि इत्यनेन आकारे परे ऋकारस्य रेफादेशः. सो पित्रादेशः. अपि अन्यः, अप्यन्यः. अकारे परे इकारस्य यकारादेशः. अत्र गृहकार्ये अभ्यासः कोऽपि नास्ति. सन्धिः सर्वैः ज्ञायते. लिखन्तु, पदं लिखन्तु. विशिष्य एवं वाक्यरूपेण अभ्यासं कुर्वन्तु. तदा एव सूत्रस्यापि अभ्यासः भवति, एवं वाक्यस्यापि अभ्यासः भवति. इतः परं यण्सन्धिः इति न वक्तव्यम्. इको यणचि इत्येव मुखे भवेत् सूत्रं. तदा एव सूत्रसहितं शास्त्रम् अधीतम् इति ज्ञायते. अस्तु. प्रश्नाः सन्ति चेत् पृच्छन्तु. Do we have to use examples only from shlokas? Of course not. I mean, if you are giving an example, you can give whatever example you want. I just showed it because they are all very famous ones. Yatra kutrapi ansandhihi bhavati. सूत्रस्य बोधनार्थं यत्र उदाहरणं दीयते तत्र शक्यते चेत् ग्रन्थे यदुदाहरणम् अस्ति तदेव यच्छन्ति चेत् सम्यक्.
So they are standard examples. It is expected that you know the standard examples. You can also give other examples as long as you are sure that it is correct. निमित्तम् अधिकारः एतयोः कः भेदः? वस्तुतः सम्बन्धः एव नास्ति. They have no relation to each other. Adhikara is a heading which is carried over a range of sutras like Samhitayam. So when there is a Samhita, there is something happening. Pratyayah iti adhikarah tasmin adhikare yadyadiyate tat sarvamapi pratyayah bhavati iti. Nimittam iti tu, it is a specific condition for any operation to happen. The adhikara can be a nimitta, as in you can have that, but nimitta is a word which is used for the specific conditions required for an operation to happen. Adhyaharaha ityasya kaha arthaha? Adhyaharaha is assumed, that is, even when a word is not specifically told in a sentence, we assume it is there because of the meaning. That is called adhyahara. Say bhavati yan ityeva asti, yan bhavati athava yan syat iti adhyaharaha kriyate. There is one or two requests about the slides. So I have made one change. Earlier we used to give the slides for each lesson separately, but the problem was that if there is a typo, it is very, very difficult for me to go back and correct all those wherever those typos are. So in this case, what we have done is we have only given the slides. They are always available as a whole. So yan ayadi sandhihi ityatra handout asti yatra sarvam asti. Okay, so if there are any errors like typing errors, I will correct it and upload it. So at the end of the chapter, you can just download the updated version if you want to get the one without typos, or you can also correct the typos as and when the classes are going on. So that is why this time individual classes I am not putting up the slides, because it becomes very difficult if there are so many versions to go back and correct the typos. Okay. Okay. Okay, we will, I think, stop today. So if there are any questions, I will take a look and answer later. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्.